Start. My name is Anvi Kulkarni. I'm studying in junior KG. My father's name is Arun Kulkarni. My mother's name is Soumya. My Bhagavad Gita teacher's name is Purnima ma'am. Om Shri Paramatmane Namaha. Atha Chaturtho Jyayaha. Jnana Yogaha. Shri Bhagavan Vacha. Imam Vivasvate Yogam. Proktavanaham विवस्वान्मनवेव्राः मनुदिक्ष्वाकवे ब्रवीत् एवं परम्परा प्राप्तम् इमं राधस्य यो विदुः सकालेनेह महता योगो नस्तः परं तपः स एवायं मया तेज्या योगः प्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति रहस्यभेदयुत्तमम् श्रीभगव अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयाम् त्वमादौ प्रोक्तवान् इति श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्त परं तपः अजोऽपि सन्नहयात्मा भूतानामीश्वरूपी सन् प्रकृतिं स्वामधिष्ठाय सम्भवामि ज्ञानमायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे जन्म कर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन वीतरागभयक्रोधाः मन्मया मामुपाश्रिताः अहमो ज्ञानतपसा भूता मद्भावमागताः ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम् मम वर्तमानुवर्तन्ते मनुष्याः पार्थ सर्वशः काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः क्षिप्रभिमानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणकर्मविभागशः तस्य कर्तारमपि मां विद्यकर्तारमव्ययम् न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मानोऽभिजानाति कर्मभिः न सपद्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं कुर्वै पूर्वतरं कृतं किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि ज्ञात्वा मोक्षसे शुभात् कर्मण्योऽपि बोधव्यं च विकर्मणः अकर्मणश्च बोधव्यं तमाहुः फलितं गहना कर्मणो गतिः कर्मण्यकर्मयोः पश्येत् अकर्मणिच्च कर्मयः समुद्धिमान् मनुष्येषु संयुक्तकृत्स्नकर्मकृत् यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानान्तकर्माणं तमाहुः फलितं बुधाः त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्यपि प्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीयत चित्तात्मा त्यक्तसर्वपरिग्रहः शारीरं केवलं कर्म पूर्वं नाम्नोति किल्बिषम् यच्चुच्चालाभसन्तुष्टः त्वन्मातीतो विमत्सरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणम् ब्रह्मार्पणं ब्रह्महविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्मसमाधिना दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माज्ञावपरे यज्ञं यज्ञेनैवोपजुहति श्रोतादीनीन्
संयमाग्नि सुजुहति शब्दादि विषयानन्ये इन्द्रियाणि सुजुहति सर्वानिन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुहति ज्ञानदीपिते द्रव्ययज्ञास्तपो यज्ञाः योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश्च यतयः संचिताव्रताः अपाने जुहति प्राणं प्राणे पानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायामपरायणाः अपरे नियताहाराः प्राणेषु जुहति सर्वे ते यज्ञविदाः यज्ञस्सपितकल्मषाः यज्ञशिष्टाच्युतकुजः याति ब्रह्म सनातनं नायं लोकोऽस्ति यज्ञस्य कुतोऽन्यः पुरुषोत्तमः एवं बहुविधा यज्ञाः इतः ब्रह्मणो मुखे कर्मजान् विद्धि तान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमया यज्ञात् ज्ञानयज्ञः परं तपः सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तत्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्षन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहम् एवं यास्यसि पाण्डव येन भूतान्यशेषेण तत्सज्ञात्मन्यतो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव वृजिनं सन्तरिष्यसि यथैतांसि समिक्तोऽग्निः भस्मसात् कुरुते अर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिः अचिरेणाधिगच्छति अन्यश्चाश्रद्धदानश्च संशयान्मा विनश्यति नायं लोकोऽस्ति न परः न सुखं संशयात्मनः योगसन्न्यस्तकर्माणं ज्ञानसञ्छिन्नसंशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय तस्मात् अज्ञानसम्भूतं हृत्स्थं ज्ञानस्थितान्मनः चित्वयं संशयं योगम् आतिष्ठोत्तिष्ठ भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानयोगो नाम चतुर्थोऽध्यायः सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः థ్యాంక్ యూ సో క్యూట్ వెరీ వెరీ గుడ్ నాన్న చాలా బాగా చెప్పావు ఓకే జస్ట్ వెయిట్ అంటిల్ రికార్డింగ్ స్టాప్స్